उतामृतत्वस्येशानः यदन्नेनातिरोहति स्वाहा एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः पादो अस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे स्वाहा त्रिपादोर्तवदयत्पुरुषः पादो अस्येह भवात्मनः ततो विष्णुं जक्रामत शासनानश्रेयभिः स्वाहा तस्मात् विराडजायत विराजो आदिपुरुषः स जातो आश्चर्यश्चत पश्चात् भूमिमदो परस्वाहा यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तोऽस्यासीदार्यं ग्रीष्मयत्मशरद्विस्वाहा सप्तास्यासन् परिदयः त्रिसप्तसमिदकृताः देवायज्ञन्तन्वानाः अभद्नं पुरुषं वसन् स्वाहा तं यज्ञं वरेषि प्रोक्षन् पुरुषं जातमकृतः तेन देवायजन्त साध्यार्षयश्च ये स्वाहा तस्मात् यज्ञा सर्वतः संवृतं वृषदाग्नं वसोगुस्तागुश्चक्रे वायुज्ञान आरण्यान् ग्राम्याश्च ये स्वाहा तस्मात् यज्ञा सर्वतः संवृतं वृषदाग्नं वसोगुस्तागुश्चक्रे वायुज्ञान आरण्यान् ग्राम्याश्च ये स्वाहा तस्मात् यज्ञा सर्वतः रुचस्सापानयज्ञिरे छन्दागंस्य यज्ञिरे तस्मात् यदुस्तस्मादजायत स्वाहा तस्मादस्वाजायन्त एके चोभयाततः गावो अजज्ञिरे तस्मात् जाता जावय स्वाहा यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्मयत्मशरद्विस्वाहा सप्तास्यासन् परिदयः त्रिसप्तसमिदकृताः देवायज्ञन्तन्वानाः अवद्नं पुरुषं वदत्व स्वाहा तं यज्ञं वरेष प्रवर्षन् पुरुषं जातमकृतः तेन देवायजन्त साध्यारुषयश्च ये स्वाहा तस्मात् यज्ञा सर्वगतः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ श्रीं श्री नमः ॐ हिरण्यवर्णां हरिणीं सवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहं स्वाहा अश्वपूर्वामृतमत्यामस्तिनादप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी जुषतां स्वाहा कांसोऽस्मितां हिरण्यप्राकारामात्राञ्ज्वलन्तीं वृत्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियं स्वाहा चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनेमीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां वृणे स्वाहा आदित्यवद्मे तपसोऽधि जातो वनस्पतिस्तव उच्चोदबिल्वः तस्य फलानि तपसानुदन्तमायान्तरायाश्च भाग्या लक्ष्मी स्वाहा उपयतु मां देवसखकीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृत्युं ददातु मे स्वाहा पृथ्वीभाषामलान् ज्येष्ठामलक्ष्मेर्नाशयाम्यहम् अभूतिमसमृद्धिं च सत्त्वानसमे गृहा स्वाहा अन्धद्वारान्द्रादर्शामृत्यपुष्टाङ्करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं स्वाहा मनसः काममाकोतिं वाचश्चपसीमहे पशूरां रूपबन्धश्च वयस्वे त्रेतां यशस्वाहा सप्तमेन प्रजाभूता मयि सम्भवकर्तमाश्रियं पात्रे मे कुले मातरं पद्ममालिनीं स्वाहा आपसृजन्तु सिद्धानि जिक्रीतवसमे गृहे देवीं मातरं श्रियं पात्रे मे कुले स्वाहा आत्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं शोर्यां निर्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा आर्द्रां यःकरणीं निष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां निर्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा तां महावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रबोधङ्गावोदाश्चोत्वाहानवन्देयं मृगाणां स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा अग्निमध्ये ओं भूस्वाहा ओं भूस्वाहा ओं भूस्वाहा ओं भूर्भुवस्सुः स्वाहा विद्यन्वा पुष्पानुकेन विसर्जयति यदा संकल्पित वास्तु होम कर्मणि परिवार होमं करिष्ये उद्यनमन्यस्वा दत्तन्देवसवितपुरुषः ओं ब्रह्मणे सुप्रभाताय स्वाहा स्वाहा ओं स्वाहा ओं इंद्राय सुराधिपते सुप्रभाताय स्वाहा ओं अग्नये तेजोधिपते सुप्रभाताय स्वाहा ओं यमाय धर्माधिपते सुप्रभाताय स्वाहा
ओम निरुते रक्षोदे सपर्वाराय स्वाहा ओम वरुणाय जलाधिपते सपर्वाराय स्वाहा ओम वायवे प्राणाधिपते सपर्वाराय स्वाहा ओम कुबेराय धनाधिपते सपर्वाराय स्वाहा ओम ईशानाय पशुपते सपर्वाराय स्वाहा ओम आदित्यादिनवग्रहेभ्यो नमः ओम आदित्याय स्वाहा ओम चंद्रमसे स्वाहा ओम अंगारकाय स्वाहा ओम बुधग्रहाय स्वाहा ओम बृहस्पते स्वाहा ओम शुक्राय स्वाहा ओम शन्ये स्वाहा ओम राहवे स्वाहा ओम केतवे स्वाहा ओम सर्वेभ्यो देवेभ्यो विष्णुपार्षदेभ्यः स्वाहा यदा संकल्पिता वास्तवम क्रमणि मध्ये संभावित मंत्रतंत्र विधि प्रयासिन्नादरेव प्राश्चित्तात्मतो देव सुखेन मूलमन्त्रेणाभ्याहुते रोषे ओम अतो देवावन्तो नयतो विष्णुचक्रमे पृथिव्या सत्त्वा स्वाहा इदं विष्णुचक्रमे त्रैदान्यदे बन्धुं समोढमस्य भागुं सरे स्वाहा ओम त्रिनिवदा चक्रमे विष्णुगोपाद आप्यादतो धर्मान् धारयन् स्वाहा विष्णु कर्माणि पश्यतो अवतानि पश्येन्द्र सहित्य सका स्वाहा तद्विष्णु अपरमं पदकं सदा पश्यन्ते सर्वया देवीव दक्षात् स्वाहा तद्विप्रा सोपन्यव जाक्रवान् दक्षमिते विष्णोरि परं वदतु स्वाहा ओम सौदर्शन निधिहाना दिशे दिशर्कधात्मकी वाक्यावाक्यानकार चंद्र भुवना स्वगमना दोकज्जु दोरकज्जु दिवदरवदु कंठवैकरिकेल्या ज्वालादार्जल्यमानाचरस्थानि ओम नमो भगवते सुदर्शनाय स्वाहा यदा संकल्पिता नूतन गृहे वास्तुदोष परिहारार्थं संकल्पित वास्तु होम कर्मणि पूर्णाहुति होमं करिष्ये लवंग यालुक ఇది కొని లేచి నిలబడి ఒక పుష్పం తీసుకొని పూర్ణాహుతి చేసేది కంప్లీట్ అన్నమాట లేచి నిలబడి ఓం పూర్ణమిదం పూర్ణమదః నాదస్వరంతో పెట్టండి పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే ఓం ఏకం ద్వే త్రీణి చత్వారి కాయిన్ రాగి కాయిన్ కాపర్ కాయిన్ ఉంటే వేసుకోవచ్చు చత్వారి పంచ షట్ సప్త अष्टौ नव दश एकादश द्वादश ओम सप्तते अग्ने समिदः सप्त जिह्वा सप्त ऋषयः सप्त धाम प्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयो नीरा प्रणुस्वा घृतेन इदं विष्णुर्चक्रमे त्रेधा निदते पदम् समूढमस्य पागुं सुरे स्वाहा स्वाहा इष्टदेवानि पूजन तलुचुकोनि अंत पुष्पं चिन्न पुष्पं पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अदोऽयं वै पूर्णाहुतिः अस्यामेव प्रविष्टति स्वाहा वसोद्धारा आजुहोति वसो मेधारा सजितवा एषा पूज्यते सुतस्य वायेन मेधाधारा मुष्मणि लोके चिन्वमानोपदिष्टितात्म्येन ज्योति तेजो वा आत्म्यं वसोद्धार तेजसेवास्मे तेजो वरुन्धे कामा वै वसोद्धार कामानेवावरुन्धे कृतिञ्जलेन सम्पूर्य वर्मणा परिवृत्य कवचायम् పాలు లేదా పాలు కొంచెం డబ్బా చేసే సరే కొంచెం పాలు అదేం వాటర్ అది కడిగి అక్కడే కుట్టేసినాం. ఓకే ओम अग्नेय सुपदाराय अस्मान् विश्वानि देववयुनानि विद्वान् योऽद्यस्मत्युपुराणमेनो भूयिष्ठान् तेन ममर्थं विधेम प्रवक्त्राय भाषये वरप्रकर्माम्य
దాంతోనే ఈజీ, దీంతోనే చేయాలి. కానీ తిప్పుతూ ఉండు. యా మెల్లి తిప్పు. ఇప్పుడు వచ్చేయాలి. వెరీ గుడ్. గుడ్ జాబ్. ఓం చెప్పండి. నమస్తే గార్గవత్యాయ, నమస్తే దక్షిణాగ్నయే, నమ ఆవాహనీయాయ, మహావేద్యై నమో నమః. నమస్కారం చేసుకోండి. మంత్రహీనం క్రియాహీనం మీరు చెప్పండి. క్రియాహీనం భక్తిహీనం ఉపాసన యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తు తే. హరి ఫైబర్ సర్వేభ్యో దేవేభ్యో నమః. అగ్నిని ఆవాహించాం కదా, ఆహ్వానించిన తర్వాత ఉద్వాసం చెప్తున్నాం. ఓం పృథివీ శాంత సాగ్నినా శాంత సామే శాంత సుజగం సమయత యో శాంత సాదిత్యేన శాంత సామే శాంత సుజగం సమయత పృథివీ శాంతిరంతరిక్షగం శాంతిర్జో శాంతిరవాంతర దిశా శాంతి.